ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः योगलक्ष्मी नमस्तुभ्यं सिद्धिबुद्धिप्रदायिनी भोगं देहि सुखं देहि योगसिद्धिं च देहि मे ॐ ह्रीं श्रीं ह्रीं योगलक्ष्म्यै नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः योगलक्ष्मी नमस्तुभ्यं सिद्धिबुद्धिप्रदायिनी भोगं देहि सुखं देहि योगसिद्धिं च देहि मे ॐ ह्रीं श्रीं ह्रीं योगलक्ष्म्यै नमः